अभिवादने अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। केन्द्रीय पथ परिवहन राजमार्ग मंत्री नितिन गडकरी अद्य श्रीनगरे कुर्यात् उच्चस्तरीयं समुपवेशनम्। अमरनाथ यात्रां समेत्य अनेक महत्वपूर्ण राजमार्गाणां विषये भवेत् अद्य समीक्षणम्। कर्णाटक राज्ये शिलादितैल्यमूल्ये प्रवर्धन विरुद्धम् अद्य भाजपा इत्येतस्य दलस्य बेंगलुरु नगरे विरोध प्रदर्शनम्। तावत् विरोध प्रदर्शनम् अभिलक्ष्य प्रशासनिक लक्ष्याणां पूर्त्यर्थं जनता प्रवञ्चनारोपः। भीषणोष्णता प्रकोपक्रमे दिल्ल्यां जलाल्पताम् अभिलक्ष्य अद्य केजरीवाल प्रशासन विरुद्धं स्यात् भाजपा इत्येतस्य दलस्य सांसदानां विरोध प्रदर्शनम्। पर्याप्त जलराशेः अवाप्त्यनन्तरमपि दिल्ली प्रशासनस्य कुनीतिकारणात् जलसङ्कटमेतत् अनुभूयमानम् इत्यस्ति आरोपः। भीषणोष्णतया निदाघलहर्या च प्रपीडितं सकलमपि उत्तरभारतम् अद्यापि न अवाप्नुयात् कथमपि शैत्यानुभवम्। अपरत्र पूर्वोत्तरदिग्वर्तिराज्येषु प्रभूततः अतीव प्रभूतायाः वृष्टेः सञ्चेतना। अद्य आचर्यमाणमस्ति त्यागबलिदानपरं पर्व ईद उल अजहा इति। ईदगाह मस्जिद इत्येतेषु स्थलेषु तावत् विशेषप्रार्थनाः सन्ति जायमानाः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः पर्व एतदालक्ष्य शुभकामनाः प्रकटितवती। क्रिकेट क्रीडायाः 20x20 विश्वचषक प्रतियोगितायां शीर्षाष्टस्थानेषु अन्तिमदलस्य निर्णयः भवेदद्य। बांग्लादेश नीदरलैंड दलयोः मध्ये शीर्षाष्टस्थानावाप्त्यर्थं संघट्टः जायमानः। साम्प्रतं वार्ताः विस्तृतीकृताः। अद्य समग्रे देशे विश्वे च ईद उल अजहा इत्येतत् पर्व आचर्यमाणमस्ति। तावत् प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्रिपदासीनां शेख हसीना इत्येताम् अभिलक्ष्य पत्रलेखनपुरस्सरम् ईद उल अजहा इत्येतस्य पर्वणः शुभकामनाः व्याहृतवान्। एतस्मिन् अवसरे प्रधानमन्त्रिणा बांग्लादेशस्य नागरिकाणाम् अपि हार्दिकम् अभिनन्दनं विहितं। प्रधानमन्त्रिणा मोदिना तावत् स्वपत्रे लिखितं यत् पर्व एतत् अस्मान् त्यागस्य, करुणायाः, भ्रातृत्वस्य च भावनाः स्मारयति, याः शान्तिपूर्णस्य समावेशी स्वरूपात्मकस्य विश्वस्य निर्माणाय अत्यपेक्षिताः सन्ति। ढाकानगरे तावत् भारतीयोच्चायोगपक्षतः उक्तं गतं यत् प्रधानमन्त्रिणा ईद उल अजहा इत्येतत् पर्व बहुसांस्कृतिकरिक्थस्य अभिन्नभागत्वेन समुपवर्णितम् इति। प्रधानमन्त्री मोदी शेख हसीनायाः सुस्वास्थ्यमपि अभीष्टवान्। वस्तुतः अद्य बांग्लादेशेन सह सम्पूर्णे विश्वे ईद उल अजहा इत्येतत् पर्व समाचर्यमाणमस्ति। जम्मूकश्मीरे सुरक्षास्थितिम् अमरनाथ तीर्थयात्रां च अभिलक्ष्य दिल्ल्यां महत्वपूर्णा गोष्ठी अनुष्ठिता जाता। केन्द्रीय गृहमन्त्री अमित शाहः गोष्ठ्याः अध्यक्षतां वहितवान्। गोष्ठ्याम् एतस्यां जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा, राष्ट्रीय सुरक्षा परामर्शदाता अजीत डोवालः, सैन्याधिकारिणः, स्थानीयारक्षाधिकारिणश्च सम्मिलिताः अभवन्। द्वयोः भागयोः एषा गोष्ठी अनुष्ठिता जाता। प्रथमे भागे जम्मूकश्मीरस्य सुरक्षा निरोध सञ्चालनस्य विषये, सीमा नियन्त्रणरेखायाः उपरि आतङ्किनां क्रियाकलापानाम् उपरि नियन्त्रणोद्देश्येन सह चर्चा जाता। तत्रैव द्वितीये भागे जून मासस्य 29 दिनाङ्कतः आरभ्यमाणायाः अमरनाथयात्रायाः द्वयोः मार्गयोः सुरक्षा सुनिश्चयनाय यात्रिकेभ्यः सौविध्यसंवर्धनार्थं च मन्त्रणा जाता। केन्द्रीय पथ परिवहन राजमार्ग मंत्री नितिन गडकरी जम्मू कश्मीरस्य विभिन्न विकास परियोजनानां प्रगति समीक्षायै तावत् अद्य श्रीनगरे उच्चस्तरीयोपवेशनस्य अध्यक्षतां कुर्यात्। उपवेशने पवित्र गुहा मन्दिरं यावत् सुचारुयात्रां सुनिश्चेतुम् अमरनाथयात्रा मार्गस्य जम्मू श्रीनगर राष्ट्रीय राजमार्गस्य च विषये चर्चा भविष्यति। अमरनाथयात्रा जून मासस्य 29 दिनाङ्कादारभ्य ऑगस्ट मासस्य 19 दिनाङ्के समाप्ता भविष्यति। लोकसभा निर्वाचनानन्तरं केन्द्रे पथ परिवहन राजमार्ग
मन्त्रालयस्य प्रभारं स्वीकृत्य नितिन गडकरी इत्यस्य राज्ये एतद् आद्यम् उपवेशनं भविष्यति। केन्द्रीय शिक्षा मंत्रिणा धर्मेन्द्र प्रधानेन नीट यूजी इत्येतस्मिन् प्रकरणे प्रकटितानाम् अनियमिततानां विषये कठोरता दर्शिता अस्ति। धर्मेन्द्र प्रधानः अवदत् यत् प्रशासनेन विषयः एषः गम्भीरतापूर्वकं परिशील्यते। असौ छात्रान् परिवारजनान् च आश्वासितवान् यत् यः अपि दोषी इति ज्ञायेत तस्य विरुद्धं नूनं काठोर्येण व्यवहरिष्यते इति। ये नीट के संबंध में दो प्रकार की अव्यवस्था की विषय सामने आई है। प्रारंभिक जानकारी ये तो आई थी, कुछ छात्रों को कम समय मिलने के कारण उनके वहां थोड़ा रोष थी, उनको कुछ वैकल्पिक ग्रेस मार्क की व्यवस्था दिया गया था, जिसको भी इस बीच में सरकार ने नामंजूर करके सुप्रीम कोर्ट के आदेश अनुसार 1563 बच्चों की पुनः परीक्षा की आदेश दे दिया है। दूसरा, दो जगह पे कुछ गड़बड़ियों की भी ध्यान आई है। मैं छात्रों को और अभिभावकों को आश्वस्त करता हूं, उसको भी सरकार बड़े गंभीरता के साथ लिया है। वो जानकारी हमको मिली है। हम वो सारा विषय को एक निर्णायक स्थिति तक ले जाएंगे। उसमें कोई भी बड़े अधिकारी हो, एनटीए की कितने भी बड़े दायित्वधारी हो, अगर वो उनमें गुनहगार पाए जाएंगे उनको भी छोड़ा नहीं जाएगा। विधि न्याय मन्त्रालयस्य राज्यमन्त्री अर्जुन राम मेघवालः जुलाई मासस्य प्रथमदिनाङ्कतः प्रभावपथे आगमिष्यमाणानाम् आपराधिकविधीनां विषये स्वप्रतिक्रियाम् अददात्। अर्जुन राम मेघवालः अभाषत यत् जुलाई मासस्य प्रथमदिनाङ्कतः भारतीय न्यायसंहिता, भारतीय नागरिकरक्षा संहिता, भारतीय साक्ष्याधिनियमाः च प्रवर्तिताः भविष्यन्ति इति। एतत् कृते राष्ट्रिय न्यायिका अकादम्यां राष्ट्रिय विधिविश्वविद्यालये च प्रशिक्षणव्यवस्था प्रवर्तमाना अस्ति। विधित्रयं संलक्ष्य जागरूकता सम्पादनाय विधिमन्त्रालयः सम्पूर्णे देशे सम्मेलनानाम् आयोजनं कारयन् अस्ति। एतस्यामेव शृङ्खलायां विधिन्यायमन्त्रालयेन ह्यः कोलकातानगरे तृतीय सम्मेलनम् आयोजितम्। 1 जुलाई से लागू होंगे भारतीय न्याय संहिता, भारतीय नागरिक सुरक्षा संहिता और भारतीय साक्ष्य अधिनियम। इसके लिए बीपीएनआरडी ये भी ट्रेनिंग दे रही है। हमारी जो जुडिशियल एकेडमी जगह जगह हैं, नेशनल जुडिशियल एकेडमी भोपाल है, हर राज्य में जो नेशनल लॉ यूनिवर्सिटीज हैं उन सब जगह इसकी ट्रेनिंग की व्यवस्था, हमारा इंफ्रास्ट्रक्चर जो खड़ा होना है, एफएसएल की जो लेबोरेटरी ज्यादा बढ़ानी है, ये सब चीजें साथ साथ चल रही है। और 1 जुलाई से ये तीनों नए कानून जो क्रिमिनल जस्टिस सिस्टम के लिए महत्वपूर्ण हैं, ये तीनों लागू हो जाएंगे। केन्द्रीय मंत्री प्रहलाद जोशी शिलातैलस्य मूल्यवर्धनविषये कर्णाटकप्रशासनं भर्त्सितवान्। तेन उक्तं यत् राज्यप्रशासनस्य उपेक्षाकारणात् कर्णाटकराज्ये शिलातैलस्य मूल्यवर्धनं जातं। तेन निगदितं यत् मोदीप्रशासनं तु मूल्यनियन्त्रणाय प्रयासरतमस्ति, किन्तु कर्णाटकप्रशासनेन सहसैव मूल्यानि वर्धितानि। प्रहलाद जोशीवर्येण कथितं यत् राज्यप्रशासनं मूल्यनिवर्तनं न करोति चेत् भाजपादलम् एतस्य विरोधं करिष्यति इति। भाजपा इत्येतस्य दलस्य प्रवक्ता शहजाद पूनावाला इत्यसौ उक्तवान् यत् देशे सर्वत्र कांग्रेसदलेन महार्घतायाः मृदङ्गवादनं विधीयते, परन्तु येषु राज्येषु स्वयं दलमेतत् प्रशासनं निभालयदस्ति तत्र तत्र महार्घतायाः अधिकभारः नागरिकेषु स्थाप्यते इति। एतेषु दिवसेषु देशस्य राजधानी नवदिल्ली जलसङ्कटरूपां समस्यां सम्मुखीकरोति। दिल्लीस्थाः जनाः प्रबलातपमध्ये जलस्य अल्पताम् आलक्ष्य नैराश्ये तदुत्पन्ने क्रोधे च दृश्यमानाः सन्ति। तावत् राज्यप्रशासनेन अधुना यावत् एतस्मिन् विषये किमपि कार्यजातं न अनुष्ठीयमानमस्ति। वस्तुतः जलार्थं समीपस्थराज्येषु निर्भरताकारणात् दिल्ल्याः प्रायः 3 कोटिमिता जनसङ्ख्या जलसमस्याम् अनुभवति।
राजधान्यां जलसङ्कटे वर्धमाने सति राजनीतिकदलानां मध्ये अपि विवादः वर्धितः। कांग्रेसदलम् आपदलं भर्त्सितवत्, अथ जलसङ्कटम् आलक्ष्य भाजपादलमपि राजधान्यां विरोधप्रदर्शनं कुर्वदस्ति। तावत् ह्यः भाजपादलस्य अध्यक्षस्य वीरेन्द्र सचदेवा इत्यस्य नेतृत्वे दिल्ल्याः 14 सङ्घटनात्मकजनपदेषु अरविन्द केजरीवाल प्रशासनस्य उपेक्षाकारणात् उत्पन्नजलसङ्कटविरोधे प्रदर्शनं जातम्। दिल्ल्याः जलसङ्कटविषये पश्चिमदिल्ली लोकसभा क्षेत्रस्य नवनिर्वाचितः भाजपा इत्येतद्दलीयः सांसदः कमलजीत सेहरावत इत्यसौ अवदत् यत् दिल्ली प्रशासनं केन्द्रप्रशासनस्य हरियाणा प्रशासनस्य च विरुद्धं मिथ्या आरोपान् विदधाति। असौ अभाषत यत् दिल्ली प्रशासनेन आरोपान् परित्यज्य स्वीय जलमण्डलस्य प्रबन्धने वस्तुतः अवधानं देयम् इति। भारतस्य उत्तरमध्यवर्तिभागानां विविधखण्डेषु भीषणोष्णतायाः प्रकोपः प्रवर्तमानः अस्ति। जून् मासस्य 19 दिनाङ्कं यावत् एवमेव स्थितिः भवेत् इत्यनुमीयते। ऋतुविज्ञानविभागेन अग्रिम 5 दिवसेभ्यः दिल्ल्युत्तरप्रदेशाभ्यां क्रमशः नारङ्गसञ्चेतना रक्तसञ्चेतना च ख्यापिता अस्ति। दिल्ली, उत्तरप्रदेश, मध्यप्रदेश, बिहार, हरियाणा, चण्डीगढ़ इत्येतेषां केषुचित् भागेषु डिग्री सेल्सियस् इत्येतस्मिन् मानाङ्कनक्रमे 44 मितात् 46 मितं यावत् तापमानम् अनुभूतं गतम्। उष्णताम् आलक्ष्य उत्तरप्रदेशराज्ये प्रथमकक्षातः अष्टमकक्षां यावत् दीयमानस्य अवकाशस्य अवधिः जून् मासस्य 24 दिनाङ्कं यावत् संवर्धितः अस्ति। ऋतुविज्ञानविभागेन मेघालये एतस्मिन्नेव मासे 19 दिनाङ्कं यावत्, असमराज्ये च 17 दिनाङ्कादारभ्य 19 दिनाङ्कं यावत् वृष्टेः अपि सम्भावना अभिव्यक्ता अस्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।